Krishna Sman Putra Dvasya Apurna Putra Dvasya Jagannath Charinasya Data Dharmapati Jagannath Charinamdisha Data Dharmapati Shamadasya Navya Namdisya Data Dharmapati Shamadasya Saha Kutumbasya Mama Napandi Chappan Mama अस्माकं सह कुटुंबानां क्षेम स्थैर्य धैर्य अभय आयुः आरोग्य ऐश्वर्य हवि वृक्षब्दं मृगवाक्यत्मसरि अपूर्ण श्रुतोद्वस्य ज्ञानस्य वीरभद्रशरणं दिशा दत्त धर्मपत्नी शब्दस्य पद्मावती नामधीश्य सह कुटुंबस्य मम अस्माकं चक्रमल्लि मम अस्माकं सह कुटुंबानां क्षेम स्थैर्य धैर्य अभय आयुः आरोग्य ऐश्वर्य हवि वृक्षब्दं मम धर्मार्थ काममोक्ष षड्विध फल पुरुषार्थ सिद्धार्थं मम इह जन्मनि सतजीवन आयुष्याभि मम सह कुटुंबानां ससंतान सौभाग्य साफल्यत मम इष्ट काम्यार्थ फल सिद्धार्थं मम श्री रमा सहित सच्चन्नारायण स्वामी वेदोक्त शास्त्रोक्त प्रकारेण यावच्छक्ति धान्य आवाहन षोडश पंचामृत मम आदित्यादि नवग्रह इंद्रादि अष्टदिक्पालक देवता ग्राम देवता अनुग्रह प्रीक्षार्थं ब्रह्मादि देवता प्रीक्षार्थं इह संभवे मम सह कुटुंबानां क्षिप्रमेव आरोपित अष्टैश्वर्य अनुग्रह प्रीक्षार्थं अदौ निर्विघ्नेन श्री महागणाधिपति पूजां करिष्ये अदो निग्रह महापुरुषोत्तम महापालनदर्शनी अदो निग्रह सायंत्य अभ्योद महाश्वसुम सिंह महापूजा कृषे ये गिलास चुट्टू फस्टरासी दम्नमट कुंभपटनी कलसे वासवसुम कलसे मध्य विष्णु कंठे समायतः मूले सर्व कुक्षव सहस्रप्तमः अर्घ्योदोस महवोम कृषे स्वावतिः पवित्रे वसस्तिः वक्तेरस्तम आभवादुस्म विश्वभूतान्य प्रणवः विराट पुरुषोत्तम रश्मिवेनः कलसे नास्तिर्यः कलसे कथमसुंदरमः कलसे नास्तिरसम इतावपिवर्दास कलसे नास्तिरतुवेनमः कलसे नास्तमसुम आवासम कलसे नास्तिरवसुवे नमः देवात्म संरक्ष्य दान रक्षणेनि कलसे गंधपुष्पसंवे नमः दान पुष्पंको आयुर्वेदवशवे नमः पुष्पंको आयुर्वेदवशवे नमः कस्मत् विष्णोः कंठे रसमायतः मूले सर्व कुक्षाव सहस्रकृतमः अर्घ्य गन्धं पूर्णे पुष्पाणि कलसे गंधपुष्प कस्मत् विष्णु कंठे समायतः मूले सर्व कुक्षाव सहस्रकृत दीपावसुंदरः अर्घ्य अस्महावो विशेषांधि पुष्पाणि कलसे गंधपुष्पे महाशिवद्वे महा देवात्मन संप्रोक्ष्य श्रीकारणेनंतु गंगे चुमने कृष्णे गोदावरी सरस्वतीः नर्मदा सिंधु कावेरी जलस्मिन् ग्रह श्रीकारणे तमलपा कृष्णे दामपादास कलसे गंधपुष्पे श्रीकारण गंगे चुमने कृष्णे गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलस्मिन् ग्रह पूजा देवं विचारते पूजा संप्रोक्ष्य देवात्मन संप्रोक्ष्य नैवेद्य पूजा संप्रोक्ष्य देवं में देवात्मन संप्रोक्ष्य असुरते प्रसस्मासुः देवात्मन संप्रोक्ष्य वम असुरते प्रसस्मासुः देवात्मन संप्रोक्ष्य नमः गणानंत वाहवस्वे नमः तमवजोत्मः वम गणानंत वाग्रम सर्वभवा वर्तभवा संकभवा सुसन्नाभवा सहस्रंग्रह गणानंत वाग्रवामहे कपिं वैनावस्त्रवस्व येषराजं ब्रह्मणां तमवदामि गणानागाग्वामहे कपिं वैनावस्त्रवस्व येषराजं ब्रह्मणां ब्रह्मस्त्रं नोदवे सरसाद्रं सद्यं संसांगं सायधं सवाहनं समासमस्य मोहयामि स्थापयामि बोध्यामि ध्यायामि संप्रयामि कुतुचुनील जलनि आपुष्टामि वस्तानः बहिर्नाश्यवश्रोतमरसवाजिनः उषदेवर्मात्रः तस्मा अनङ्गमापुः श्रीमहागणाधिपते नमः शुद्धदासं वस्त्रं समर्पयामि विघ्नोपेतवदनः कुत्तु बिट्टि गंगन कृष्ण कुत्तुवे इट्टुन्नः वस्त्रं समर्पयामि मुखे आचमनीयं कुरुतां भवति मुखे आचमनीयं समर्पयामि रुद्रकी गन्धं कुंकुमटा विदेशं श्री महागणाधिपते नमः वस्त्रं समर्पयामि विघ्नोपेतं समर्पयामि श्री महागणसुत्वेन स्तम्म एवात्मन्वे स्तम्म गजाननं सत्वेन स्तम्म एवात्मन्वे नमः विघ्नोपेतं समर्पयामि गन्धजलनि गन्धद्वारां द्वारादुषां मृतपुष्टां ऋषिः येषवसरभूतानां तामिपकस्रम्म वस्तु आयनिदेवरायने दुष्णेः अद्राक्षमरे गानसंस्रहाय वनकर्णात् वृक्षं समर्पयामि अक्षरे पुष्पे पूजयामि पूर्वोच्चस्वरणे ओम गं गणपते
ओम शिवगाय नमः एकदन्ताय नमः कमलाय नमः गजगन्धाय नमः लंबोदराय नमः विग्रहाय नमः विघ्नराजाय नमः धूमकेतुवाय नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः स्वरवर्णाय नमः हेरम्बाय नमः सर्वसिद्धिये नमः श्रीमहागणाधिपतये नमः नानावसकलमल मतृषाक्षं समर्पयामि धूपं చూపించండి धूपं मनश्वेतुकेन रसयितुमदिवानं धूपो यत्कृहित श्रीमहागणाधिपतये नमः धूपमाग्रापयामि प्रत्यक्षतः धूपमाग्रदीपं दर्शयामि दीपाराधన నమస్కరించుకోండి అక్షంతలు వేయండి దీపారాధన దగ్గర దీపం తత్వే నమస్తే నమః దీవాత్మ సంరక్షతే నమః దీపతం తే నమః దీపాధ్వంసతే నమః సాధ్యం త్రియుక్త సంయుక్తం పురణాదిమృతహారం త్రిలోక్యం ప్రవాహ విషాద్ విషాద్ దేవాత్మాత్మహే రాహిమాంతం ధర్మోస్మహే నమః గణపతే నమః ధూపదీపాంతః ద ఆచమ్యం సమర్పయామి వినాయక ओम विश्वाह तद्भो देवश्रेणिः निजो यूनः ततो जसन्तपरसपतोपराश्रेः श्रीमहागणाधिपतये नमः औषधाधर्म गुरुपारः दिव्यं समर्पयामि गुरुधर्म गुरुनेत्रं समर्पयामि ओम प्राणाय स्वाहा अपनाय स्वाहा समनाय स्वाहा ब्रह्मणे स्वाहा मध्यमज्योतिवनं समर्पयामि मोक्षपणिविलिपेट्ला अष्टो प्रश्नवादुषयामि द आचमनं समर्पयामि चरणपुल తీసుకోండి भोगी प्रसर्पोरै नागवलदिरेकं मुक्ताश्रमायकं धामोल चिरवडे चिरकोक्ता श्री महागणाधिपतये नमः ताम्बूलं समर्पयामि श्री महागणाधिपतये नमः ताम्बूलं समर्पयामि नीराजनं कर्पूरं कर्पूरं अघोरेभ्यो गरुरेभ्यो सर्वेभ्यो सर्वेभ्यः नमस्ते विश्वेश्वरमहे जगन्दुष्टये नमः सम्राट विश्वेन्द्रहे लक्ष्मी राक्षसमुखे हिरण्यवाक्यपूर्णं दधाति पदाभ्यो जगन्मङ्गलानि भवतु हमरा షాక్ ఉంది షాక్ అని కత్తిరి కానీ దానిలో హెల్మెట్ కరెక్ట్ అఘోరేభ్యో గోరేభ్యో సర్వేభ్యో సర్వేభ్యః కనపడుతుంది ఎంత सम्राम विश्वेन्द्रहे लक्ष्मी राक्षसमुखे हिरण्यवाक्यपूर्णं दधामतभ्यो हेगतमङ्गलानि भवन्तु भवन्तुः श्रीमहागणाधिपतये नमः आनन्दकर्पूर नीराजनं समर्पयामि सप्तधीरस्थितमङ्गलानि भवन्तुः नित्यधीरस्थितमङ्गलानि भवन्तु सप्तधीरस्थितमङ्गलानि भवन्तुः श्रीमद्रमाणं गोविन्दोः सप्तधीरस्थितमङ्गलानि भवन्तु श्रीमहागणाधिपतये नमः आनन्दकर्पूर नीराजनं समर्पयामि महाकाय कोटि सूर्य समप्रभ निर्विघ्नं गुणमयदेव सर्व कार्येषु सर्वदा गणपतिप्रसादं सरसागुण्डस्वाश्येन्द्रिये प्रतिष्ठिते मनसो कोरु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 
దీర్ఘమానోభూతిః శతమిత్రుతమాయుః ఓం గణానాం త్వః ఆకులు ఒక్క ఖర్జూరకాయ చెరడ తీసుకుని ఒక పువ్వు అది పెడుతుంది ఓం గణానాం త్వః గణపతి వామహే కవం క్రీనామస్త్రవస్త్వం జయశ్రీరాజాం బ్రహ్మణాం బ్రహ్మస్త్రన్నార్ మధ్యమ సమ్మార్ మధ్యమ సన్మర్షాభూతాభ్యుస్తవే మహా వాహయామి స్థాపయామి పూజయామి ఓం బ్రహ్మాదివానాం ద్వేకష్ప్రవానాం శమృగానాం శైలాసం బ్రహ్మదసవాహయామి స్థాపయ పూజయామి ఓం బ్రహ్మాదివానాం దర్శవే నమః వివేత్మన్వే నమః దేవాత్మనం సంపృక్షవే నమః సజ్జోజాతుషే నమః వివేద్భవాయ నమః ఓం దేవదేవానాం ద్వే స్వః దేవాత్మనం ద్వే నమః బ్రహ్మాదసవాహయామి స్థాపయామి పూజయామి పూర్వం జనత్వే నమః సజ్జోజాతుషే నమః వివేద్భవాయ నమః వామదేవాయ నమః येषन्द्वे नमः रक्षावधाभ्यो नमः सुमुहूर्तकालस्यावधानस्ये तेषन्द्वे नमः देवात्मन संरक्षणे नमः देवात्मन संरक्षणे नमः सज्जोजातपशुते महत्वाय नमः देवात्मन संरक्षणे नमः सज्जोजातपशुते नमः महासुते नमः सज्जोजातपशुते नमः देवात्मन संरक्ष्य